श्रीगुरुभ्यो नमः हरिः ओम् आगमार्थं तु देवानां गमनार्थं तु रक्षतां कुरु घण्टारवन्नित्यं देवताह्वानलाञ्छनम् एषर्थोहर श्रीबान्धवासवराजनः अनेन घण्टामभ्यर्थभारजेत्तामरोहरं देहो देवालयः प्रोक्तो जीवो देवस्नाशवः यजैर्ज्ञानजन्माद्यं सोऽहं भावेन पूरयेत् उत्तप्तो जलकाञ्चनेररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फारिकवित्तिका बिलश्रीस्तम्भैश्चैभीष्मैः द्वारीश्चामरतराजहसिते शोभाभिर्मण्डितेः तत्रान्यैरविचित्रसङ्गसबले प्रोत्पासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डवैतैश्चिरेष्टितोपार्कैः नानारत्नविम्बदैश्चकलशैरत्चन्द्रोभावकं माणिक्योज्ज्वलदीपदैप्यरचिते लक्ष्मीविलासात्मनं ध्याजेर्मण्डपमर्तनेषुकलशे एवं सारगः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये ओं पूर्वद्वारे द्वारश्रीमहाधात्रेर्मविधात्रेर्मः दक्षिणद्वारे द्वारश्रीमः चण्डार्मः प्रचण्डार्मः पश्चिमद्वारे द्वारश्रीमः ध्वजार्मः विजयार्मः उत्तरद्वारे द्वारश्रीमः शङ्खनिधजैर्मः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि ओं ह्रीं परमात्मातिशैरगुरुपारम्पर्यक्रमेण स्वगुरुपादाम्बुजं यावत्तावत् प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुदलं छन्दः कूर्मोदेवता आसनविनियोगः पृथ्वीद्वया धृता लोकादेवित्वमुष्टनाधृता देवी पवित्रं गुरुडासनमूर्मासनार्वः अपसर्पन्दे भूता जय भूता भूमि समस्ताः जय भूता विघ्नकर्तारस्तेन सन्दुर्वाचना तीक्ष्णदमष्ट्रमहाकाजाकल्पान्तदहनोपमाभिर्वायवस्तुभ्रमृत्यान् धातुमर्हसि अपक्रामन्त भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे ओं क्षं लं लं यं अस्त्राय भट ओं गुरुभ्यो नमः गङ्गणपतैर्मातुं दुर्गायै माक्षं क्षेत्रपालामसंसरस्वतीर्मापं परमात्मनैर्मः प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मनैर्मः प्राणायामि विनियोगः ओमापो ज्योतिरहोमं ब्रह्मावोर्भुवस्वरो ओं नमो नारायणाय गङ्गाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगङ्गे श्रीभागीरथि तच्छञ्जोरावृणीमहे गातुं विद्याजा गातुं युद्धमृजरीभिः स्वस्तिरस्वः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातु भैषन्नोऽस्तु दिवरेशन्निषप्रे ओं शान्ति शान्ति शान्तिः आत्मशरीरस्तु कलशार्तिलिङ्गरिषे कलहस्य मुखे विष्णुकण्ठैर्विमाग्राः मूले तत्र स्तो ब्रह्मार्थे मातृगणास्ताः क्षोताग्रासवे दीपावन्दाः ऋग्वेरोथ यजुर्वेद समवेरोह्यद्रवणः अङ्गैष्टशिरासवे कलन्द्रात्र गायत्री सावित्री शान्तष्टिकरी तथा आयान्तुमदेहस्यक्षकारकाः सर्वे सम्प्रदासरितस्तीर्थान् निरादाः गङ्गे जमने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु ग्रहदेवताभ्यो नमः ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे स्वदक्षिणदिग्भागे भूमौ चतुस्मण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खन्निधाय ॐ इति प्रणवेन शङ्खाय नमः चक्राय नमः क्षं नरहि भव क्षममृते भव शङ्खं दण्डार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्मे पद्मगर्भाय देवीः तन्नशङ्खप्रचोर्याद् पद्मगर्भाय देवीः तन्नशङ्खप्रचोर्याद् पद्मगर्भाय देवीः तन्नशङ्खप्रचोर्याद् शङ्खतीर्थं कलशोदकेन निक्षिप्य देवस्य मूर्ध्यस्त्र प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यसितन्तोजं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्मात्यायुधं दहेत् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे आत्मनैर्मन्त्रात् परमात्मने गन्धपुष्पाक्षतधूपरीपरिवेद नमस्कारादोपचारपूजा समर्पयामि भो दीपदेवरूपसम्मुखसाक्षी विघ्नकरायावत् कर्मसमाप्तः स्यात् तावत् पुनस्तरो भव दीपाधारयन्त्रार्मः करिष्यमाणकर्मणः निर्विघ्नैर्प्रतिमाप्त्यर्थं श्रीमहागणपतिप्रधानसिद्ध्यर्थं महागणपतिपूजां करिष्ये ओं गणानां त्वा गणपतिं भवामहे कविं कवीरमुपवशवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविसीर्धात्रम् ओं भूर्भुवस्वरों श्रीमन्महागणपतिं आवाहयामि आवाहितमहागणपतये नमः ओं सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः अर्चनापूजां समर्पयामि ध्यानं समर्पयामि आवाहनं वाद्यं वर्गम् आचमनं स्नानवस्त्रं धूपमाघ्रापयामि वनस्पतिरसोत्तन्नगन्धाढ्यो धूपोष्माघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं प्रकर्तयुक्तं वह्निना योडितं मया दीपं ग्रहाणदेवेश त्रैलोक्यतिमिरापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विदारेतत्सवितृवरेण्यं भर्गो देवश्रीमहेति योजो प्रचोदयात् समप्रदीभव सत्यं दुर्तेन प्रशञ्जामि महागणपतये नैवेद्यार्थेन
कदलीफलन्दवहानि वेद्यन्वेर्यामे व्रतमस्तु अमृतावसमदे स्वाहा प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा पानाय स्वाहा मणे स्वाहा मध्ये मध्यव्रतमाद्यं समर्पयामि समर्पित कदलीफलन्दवहानि वेद्यं विसर्जयामि तृप्तिरस्तु नीराजने विनियोगः नीराजनार्थे पुष्पाक्षतां समर्पयामि सकलाराधन ईश्वर्चितमस्तु कुम्भोदराय नमः तृप्तिरस्तु सकलाराधन ईश्वर्चितमस्तु ओम क्षेत्रस्यादिवदं प्रार्थयेत् क्षेत्रस्य पदनावयगं हितेने विरामसेकामश्वं पोषजित्तासरोपणातीर्षे क्षेत्रवानाय नमः वास्तो अष्पदे प्रजाने ह्यस्मान् स्वामेषोनमेवो भवानः यत्ते यत्त्वेवहे प्रतिन्नोजः स्वहन्न एतद्विपदेशं कल्परे अमी भावास्तोष्पदे विश्वारूपाण्या विशन् सखा आसुषेव एदिनः गणपतिक्षेत्रपालमास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवृत्राग्रे भूतस्य नाथः पुतरेगादे सदाधार पृथिवीञ्जापते माङ्गस्मै देवाय हविषा विधेमा सुवर्णपुष्पदक्षिणां समर्पयामि ॐ सुमुखश्चैकरन्तश्चाकपिलो गजगण्डकः लम्बोदरश्चविगडो विघ्नादो गणाधिपः धूम्रके दुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशैतानि नामानि पठेषु विद्यारम्भे विवाहे प्रवेशे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य राजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ॐ स्वस्ति श्री कृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्यानिष्टो राज्ञजा प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भृतखण्डे महाभैरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्ठिसंवत्सराणां मध्ये क्रोधिनां संवत्सरस्य दक्षिणायने वर्षऋतौ श्रावणमासे कृष्णपक्षेऽद्या सप्तम्यां तिथौ भानुवासरेक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् आदादि अविद्यावासनजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः सूरज बालाजी नामधेयस्य उत्तराभाद्रा नक्षत्रेजातस्य भुविक् नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य सूरज हिरेभट्ट नामधेयस्य उत्तराभाद्रा नक्षत्रेजातस्य प्रेमानाम्याः चित्ता नक्षत्रेजातायाः रामा सालियान् नामधेयस्य अनुराधा नक्षत्रेजातस्य श्रीसङ्गय्य नागय्य हिरेभट्ट नामधेयस्य भरणी नक्षत्रेजातस्य चैत्रानाम्याः रेवती नक्षत्रेजातायाः अजय बीएस नामधेयस्य धनिष्ठा नक्षत्रेजातस्य सुनीता तिवारी नाम्याः स्वाति नक्षत्रेजातायाः बालसुब्रह्मण्य नामधेयस्य रामलिङ्गं नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य सुजाता नाम्याः मृगशिरा नक्षत्रेजातायाः कौशिक नामधेयस्य धनिष्ठा नक्षत्रेजातस्य ममता हेगडे नाम्याः शतविषा नक्षत्रेजातायाः प्रतीक्षा नाम्याः स्था नक्षत्रेजातायाः उदयकुमार नामधेयस्य कृतिका नक्षत्रेजातस्य मंजुला बसवराज हत्तरखि नामधेयस्याः विशाखा नक्षत्रेजातायाः मंजुनाथ नामधेयस्य ज्येष्ठा नक्षत्रेजातस्य तरुण नामधेयस्य पूर्वाफल्गुनी नक्षत्रेजातस्य गुरुमूर्ति नामधेयस्य शतविषा नक्षत्रेजातस्य अपूर्वा कुलकर्णी नाम्याः अनुराधा नक्षत्रेजातायाः राजशेखर नामधेयस्य विशाखा नक्षत्रेजातस्य गीता नाम्याः भरणी नक्षत्रेजातायाः धन्यकुमार नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य लक्ष्मीप्रसाद नामधेयस्य भरणी नक्षत्रेजातस्य निड्यमले अरुण नामधेयस्य चित्ता नक्षत्रेजातस्य धनञ्जय परशुराम नायक नामधेयस्य पूर्वाषाढा नक्षत्रेजातस्य वृद्धि महेश नामधेयस्य रोहिणी नक्षत्रेजातस्य महादेवय्य नामधेयस्य मूला नक्षत्रेजातस्य लोकेश नामधेयस्य भरणी नक्षत्रेजातस्य प्रकाश नामधेयस्य श्री नक्षत्रेजातस्य वसंत शिरूर नामधेयस्य रोहिणी नक्षत्रेजातस्य पुरुषोत्तम नामधेयस्य रेखा मोनिश नामधेयस्य स्था नक्षत्रेजातस्य पालाक्ष्यपत्तार नामधेयस्य अश्विनी नक्षत्रेजातस्य नवीन कुमार नामधेयस्य अनुराधा नक्षत्रेजातस्य सुजन नामधेयस्य स्वाति नक्षत्रेजातस्य बालकृष्ण नामधेयस्य मूला नक्षत्रेजातस्य शिवकुमार नामधेयस्य श्रवणा नक्षत्रेजातस्य कुमारेश नामधेयस्य कृतिका नक्षत्रेजातस्य अश्विनी नाम्याः नक्षत्रेजातायाः मल्लिकार्जुन कुंपू नवर नामधेयस्य चित्ता नक्षत्रेजातस्य जगदीश नामधेयस्य प्रभय्य जडी मठ नामधेयस्य उत्तराषाढा नक्षत्रेजातस्य हरीश नामधेयस्य शेषा नक्षत्रेजातस्य पांडुरंगय्य नामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य सागर नामधेयस्य चित्ता नक्षत्रेजातस्य नवीन नामधेयस्य पूर्वाफल्गुनी नक्षत्रेजातस्य
धर्मराजनामधेयस्य अनुराधानकृतेजातस्य कृष्णाचार्यनामधेयस्य वृहरानकृतेजातस्य लिङ्गराजनामधेयस्य भरणीनकृतेजातस्य मञ्जुनाथनामधेयस्य वासुदेव अशर्मणः पूराषाढानकृतेजातस्य भूमिकानां याः उत्तराषाढानकृतेजातस्य कार्तिकनामधेयस्य मृगशिरानकृतेजातस्य सुरेश चन्द्रकान्त वीराधरनामधेयस्य पुत्रावृत्नीनकृतेजातस्य रङ्गनाथनामधेयस्य चित्तानकृतेजातस्य तेजस्विनीनाम्याः पुष्यानकृतेजातायाः श्रीनाथ BL नामधेयस्य षोडानकृतेजातस्य डोर् पूर्विकनामधेयस्य रेवतीनकृतेजातस्य अश्विनीनाम्याः पुराभाद्रानकृतेजातायाः रामकृष्णञ्जनामधेयस्य चित्तानकृतेजातस्य जीवन्नामधेयस्य उत्तराषाढानकृतेजातस्य श्यामनामधेयस्य पुनानकृतेजातस्य विजयलक्ष्मीनाम्याः रोहिणीनकृतेजातायाः नागराजमादेवी नागराजनामधेयस्य उत्तराषाढानकृतेजातस्य प्रशान्तनामधेयस्य चित्तानकृतेजातस्य महेशनामधेयस्य मूलानकृतेजातस्य हेमन्तनामधेयस्य पुष्यानकृतेजातस्य अनिलकुमारनामधेयस्य पूर्वाभाद्रानकृतेजातस्य अभिषेकनामधेयस्य अश्विनकृतेजातस्य श्रीहाराम्याः शतभिषानकृतेजातायाः चैत्रानाम्याः श्रीनकृतेजातायाः सिद्धप्पनामधेयस्य शतभिषानकृतेजातस्य चित्रावतीनाम्याः रेवतीनकृतेजातायाः सुभिक्षारयीनाम्याः आश्लेषानकृतेजातायाः गङ्गाधरामधेयस्य आर्द्रानकृतेजातस्य केदारी यल्लप्प कोणकुम्भिनामधेयस्य शतभिषानकृतेजातस्य सुब्रह्मण्यं नामधेयस्य शतभिषानकृतेजातस्य शतभिषानकृतेजातस्य निधि नरसिंहनायकनाम्याः पुष्यानकृतेजातायाः राधिकानाम्याः स्वातीनकृतेजातस्य सञ्जेशकुमारनामधेयस्य अनुराधानकृतेजातस्य विरूपाक्षप्पनामधेयस्य पुराणकृतेजातस्य मधु जयप्परळिनामधेयस्य मधानकृतेजातस्य यशवन्तनामधेयस्य अश्विनीनकृतेजातस्य चैतन्यनामधेयस्य अश्विनीनकृतेजातस्य शान्तु पडिगेरनामधेयस्य अश्विनीनकृतेजातस्य शिवप्पपूजारिनामधेयस्य वृणीनकृतेजातस्य कालस्वामिनामधेयस्य वृणीनकृतेजातस्य वासुदेवनामधेयस्य बृहरानकृतेजातस्य राजेशनामधेयस्य स्वातीनकृतेजातस्य अजित प्रभु नामधेयस्य शतभिषानकृतेजातस्य मेघश्रीनाम्याः मघानकृतेजातायाः मञ्जुनाथनामधेयस्य श्रीशानकृतेजातस्य रमेशश्रीनामधेयस्य पुराषाढानकृतेजातस्य दाक्षायिणीनाम्याः पूर्वाभाद्रानकृतेजातस्य रङ्गस्वामिनामधेयस्य रोहिणीनकृतेजातस्य पुट्टराजनामधेयस्य आश्लेषानकृतेजातस्य मञ्जुला हेगडेनाम्याः मृगशिरानकृतेजातायाः आनन्दशिवण्ण हुल्यप्पनवर्नामधेयस्य रोहिणीनकृतेजातस्य भार्गवी राघवेन्द्रनामधेयस्य पूर्वाभाद्रानकृतेजातस्य मल्लिकार्जुननामधेयस्य अनुराधानकृतेजातस्य सिद्धरामेश्वरस्वामी हिरेमठनामधेयस्य मघानकृतेजातस्य चन्द्रशेखरनामधेयस्य अश्विनीनकृतेजातस्य वेनक श्रीनिवासनामधेयस्य उत्तराषाढानकृतेजातस्य शनः पूर्वीनामधेयस्य मघानकृतेजातायाः शम्भुलिङ्ग हव्यकनवर्नामधेयस्य हवकनवर्नामधेयस्य श्रवणानकृतेजातस्य सतीश अड्कर्नामधेयस्य मूलानकृतेजातस्य हालेशनामधेयस्य पुराफल्गुनीनकृतेजातस्य रमेश पूजारिनामधेयस्य कृतिकानकृतेजातस्य रामानुजं रामरञ्जिनी भण्डारीनाम्याः उत्तराभाद्रानकृतेजातस्य रामनाथ मरडिनामधेयस्य रेवतीनकृतेजातस्य पवननामधेयस्य उत्तराफल्गुनीनकृतेजातस्य मंजुनाथनामधेयस्य मघानकृतेजातस्य तारकेश्वरनामधेयस्य स्वाधीनकृतेजातस्य सात्विकनामधेयस्य बृहरानकृतेजातस्य अक्षदानाम्याः अर्द्रानकृतेजातायाः रोशन्नामधेयस्य धनिष्ठानकृतेजातस्य पुष्पाराम्याः स्थानकृतेजातायाः काव्यापिल्लद्नामधेयस्य चित्तानकृतेजातस्य पुष्पिदानाम्याः आर्द्रानकृतेजातायाः मधुनाम्याः मघानकृतेजातस्य नागराजनामधेयस्य मूलानकृतेजातस्य सचिन्नामधेयस्य पूर्वाभाद्रानकृतेजातस्य कृतार्थनामधेयस्य उत्तराषाढानकृतेजातस्य पूजामोहनगौडनामधेयस्य पूजामोहनगुरुवनामधेयस्य पुराफल्गुनीनकृतेजातस्य श्रेयस्नामधेयस्य उत्तराषाढानकृतेजातस्य नागराजनामधेयस्य अश्विनीनकृतेजातस्य जयश्रीनाम्याः धनिष्ठानकृतेजातायाः महालक्ष्मीनाम्याः मघानकृतेजातायाः अमराराम्याः श्यानकृतेजातायाः सौम्यानाम्याः पुराषाढानकृतेजातस्य अरुणकुमारनामधेयस्य अरुणकुमार मुंडाजनामधेयस्य आर्द्रानकृतेजातस्य परमेश्वरप्प महदिमनिनामधेयस्य रेवतीनकृतेजातस्य जयशङ्करनामधेयस्य उत्तराषाढानकृतेजातस्य चेतन ईरप्प मंगलुडिनामधेयस्य पुनर्सोरकृतेजातस्य नागराजनामधेयस्य अनुराधानकृतेजातस्य सन्निधि श्रीनिवासनामधेयस्य रेवतीनकृतेजातस्य चक्रवाणी वाक्ले नामधेयस्य रेवतीनकृतेजातस्य अशोकनामधेयस्य वृणीनकृतेजातस्य गीताञ्जलीनाम्याः धनिष्ठानकृतेजातायाः तन्मयीनाम्याः स्वाधीनकृतेजातायाः लीलाजनामधेयस्य मघानकृतेजातस्य
पवन धर्मस्थलनामधेयस्य अर्द्रानकृतेजस्य अर्द्राप्रथमराज जक्कलिनामधेयस्य निष्ठानकृतेजस्य अर्जुनाथनामधेयस्य मखानकृतेजस्य शकुन्तलानाम्याः मूलानकृतेजाताजाः महेश पाटील नामधेयस्य पुष्यानकृतेजस्य बालपुरणीकृष्णनामधेयस्य उत्तराषाढानकृतेजस्य कविता गौडरनामधेयस्य वृषरानकृतेजस्य विश्वनाथनामधेयस्य स्थानकृतेजस्य शान्तारामकामतनामधेयस्य वरोसोर्कृतेजस्य विश्वनाथ कल्मठनामधेयस्य रोहिणीनकृतेजस्य प्रवीण कुमार नामधेयस्य पूरा उत्तराफलकुनीनकृतेजस्य हरीश पूजारी नामधेयस्य पुष्यानकृतेजस्य प्रवीण नामधेयस्य उत्तराफलकुनीनकृतेजस्य जगदीश नामधेयस्य उत्तराषाढानकृतेजस्य प्रियानन्दनामधेयस्य स्थानकृतेजस्य निरञ्जन नामधेयस्य मघानकृतेजस्य प्रभुदेव नामधेयस्य चित्तानकृतेजस्य काटलिङ्गेश्वर नामधेयस्य कृतिकानकृतेजस्य तेजस् नामधेयस्य विशाखानकृतेजस्य मंजुला नाम्याः पुष्यानकृतेजस्य रमाकान्त नागेश कुलकर्णी नामधेयस्य मघानकृतेजस्य कुमार नामधेयस्य पुष्यानकृतेजस्य डिंपल गौड़ नामधेयस्य आश्लेषानकृतेजस्य भरत शंकर नायक नामधेयस्य उत्तराभाद्रानकृतेजस्य बालचंद्र नामधेयस्य चित्तानकृतेजस्य चेतन नामधेयस्य शतभिषानकृतेजस्य सुमानाम्याः कृतिकानकृतेजाताजाः हेमंत कुमार नामधेयस्य पुष्यानकृतेजस्य शोभा नाम्याः श्रवणानकृतेजाताजाः रूपा नवीन दक्ष नामधेयस्य रोहिणीनकृतेजस्य विवेक राव नामधेयस्य रोहिणीनकृतेजस्य अनुसूया बडिगेत नामधेयस्य मघानकृतेजस्य सुभाष चंद्र नामधेयस्य पूर्वाषाढानकृतेजस्य सुब्रह्मण्य नामधेयस्य नवि अश्विनकृतेजस्य बालचंद्र ईश्वरं ब्याडगी नामधेयस्य रोहिणीनकृतेजस्य वीरेश नामधेयस्य गिरीश नामधेयस्य रोहिणीनकृतेजस्य पुरुषोत्तम नामधेयस्य स्थानकृतेजस्य अंबिका नाम्याः उत्तराषाढानकृतेजस्य रवीन्द्रके नामधेयस्य पूर्वाफल्गुनीनकृतेजस्य नरसिंहमूर्ति नामधेयस्य अनुराधानकृतेजस्य मनमंथ मुरली नामधेयस्य रोहिणीनकृतेजस्य गणेश नामधेयस्य रोहिणीनकृतेजस्य निखिल नागरेड्डी नामधेयस्य वर्णीनकृतेजस्य मणिकण्ठ नामधेयस्य मूलानकृतेजस्य कृष्ण नामधेयस्य रोहिणीनकृतेजस्य शंकर नामधेयस्य आर्द्रानकृतेजस्य सतीश हरसूर नामधेयस्य पूर्वाषाढानकृतेजस्य नवीन नामधेयस्य अनुराधानकृतेजस्य घौजिया नाम्याः उत्तराभाद्रानकृतेजस्य दुर्गा प्रसाद नामधेयस्य कृतिकानकृतेजस्य हेमंत कुमार नामधेयस्य पुष्यानकृतेजस्य बालकृष्ण रेड्डी नामधेयस्य उत्तराषाढानकृतेजस्य सविता नाम्याः पूर्वाभाद्रानकृतेजस्य रितन्या नाम्याः चित्तानकृतेजाताजाः शिवाक्ष नामधेयस्य श्रवणानकृतेजस्य निधि नरसिंहनायक नामधेयस्य पुष्यानकृतेजस्य मारुति नामधेयस्य रोहिणीनकृतेजस्य चंद्रन नामधेयस्य मघानकृतेजस्य एन राजू नामधेयस्य वृषरानकृतेजस्य पवन नामधेयस्य शतभिषानकृतेजस्य किरण नामधेयस्य पुष्यानकृतेजस्य अजित जयराम शेट्टी नामधेयस्य शतभिषानकृतेजस्य प्रदीप नामधेयस्य अर्द्रानकृतेजस्य देवराज नामधेयस्य स्थानकृतेजस्य देवराज नामधेयस्य रेवतीनकृतेजस्य दीपा विश्वनाथ नामधेयस्य पुत्राफल्गुनीनकृतेजस्य सोमशेखर नामधेयस्य पूर्वाभाद्रानकृतेजस्य ईरण्ण नंदिकोल नामधेयस्य रोहिणीनकृतेजस्य शंकर नामधेयस्य वृणीनकृतेजस्य शालिनी नाम्याः श्रवणानकृतेजस्य शरणबसव कुलकर्णी नामधेयस्य दृष्टानकृतेजस्य कन्नडदास नामधेयस्य मृषरानकृतेजस्य सहरा नायक नामधेयस्य शशानकृतेजस्य लोकेश नामधेयस्य भरणीनकृतेजस्य शीलजा हेगडे नामधेयस्य पुष्यानकृतेजस्य रूपा बसवगौड़ नामधेयस्य स्वाधीनकृतेजस्य रक्षित नितिन कुमार नामधेयस्य चित्तानकृतेजस्य तुलसीदास कन्नय्य देवाडिग नामधेयस्य वृणीनकृतेजस्य प्रसाद नामधेयस्य मृषरानकृतेजस्य शरत् नामधेयस्य श्रवणानकृतेजस्य रविकुमार नामधेयस्य रोहिणीनकृतेजस्य लक्ष्मी आर नामधेयस्य शेषानकृतेजस्य जयगौड़ नामधेयस्य राधानकृतेजस्य प्रदीप नामधेयस्य उत्तराषाढानकृतेजस्य बसवनगौड़ नामधेयस्य पुष्यानकृतेजस्य हनेश नामधेयस्य श्रवणानकृतेजस्य लता पूजारी नाम्याः पुष्यानकृतेजाताजाः गंगाधर स्वामी नामधेयस्य दृष्टानकृतेजस्य शिवकुमार नामधेयस्य श्रवणानकृतेजस्य श्रीनाथ नामधेयस्य चित्तानकृतेजस्य चंदन नामधेयस्य श्रीनकृतेजस्य मंजुनाथ नामधेयस्य कृतिकानकृतेजस्य मंजुनाथ नामधेयस्य पुष्यानकृतेजस्य प्रेमकुमार आनंद आचार्य नामधेयस्य स्वाधीनकृतेजस्य विश्वंशनिः नामधेयस्य उत्तराभाद्रानकृतेजस्य दिव्यलता नाम्याः अश्लेषानकृतेजाताजाः रामरंजनी नाम्याः उत्तराभाद्रानकृतेजस्य त्रिनेत्र नामधेयस्य विशाखानकृतेजस्य चंद्रशेखर नामधेयस्य रेवतीनकृतेजस्य वरुण नामधेयस्य मृषरानकृतेजस्य मंजुनाथ शेट्टी नामधेयस्य रोहिणीनकृतेजस्य अशोक नामधेयस्य अश्विनकृतेजस्य वसंत नामधेयस्य शतभिषानकृतेजस्य अरुणा नाम्याः अश्विनकृतेजाताजाः
अभिलाषनामधेयस्य कृतिकानकृतेजस्य अभिप्रकाशनामधेयस्य अवघारकृतेजस्य अभिकुमारनामधेयस्य चित्तानकृतेजस्य संगमेश यवनपरामधेयस्य देवनगांवरामधेयस्य षड्विधानकृतेजस्य मारुतीनामधेयस्य स्थानकृतेजस्य श्रीराम्याः श्रवणकृतेजस्य मल्लिकार्जुनामधेयस्य अवघारकृतेजस्य सौजन्यानाम्याः यतेनकृतेजाताजाः मदन्नामधेयस्य उत्तराभाद्रानकृतेजस्य तिरुमलेशनामधेयस्य विशाखानकृतेजस्य सुमाशंकराचार्यनामधेयस्य षड्विधानकृतेजस्य विराजकनामधेयस्य अश्विनीनकृतेजस्य अश्विनीनाम्याः कृतिकानकृतेजाताजाः सौम्यश्रीनाम्याः कृतिकानकृतेजाताजाः ऋतिक्नामधेयस्य स्वातीनकृतेजस्य अप्पूनामधेयस्य कृतिकानकृतेजस्य सुरेशनामधेयस्य षड्विधानकृतेजस्य युवराजनामधेयस्य अनुराधानकृतेजस्य पृथ्वीराजनामधेयस्य पूर्वाभाद्रानकृतेजस्य शिवानन्दचौगलानामधेयस्य स्वातीनकृतेजस्य सर्वेषां सह कुटुम्बानां क्षेमस्थैर्यविजयारोग्य ऐश्वर्यावृद्ध्यर्थं धर्मार्थकं मोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासाद् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु जाग्रत्स्वप्नवृत्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहवदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमनोद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेदधान्यरूपगुरुस्तेजशूद्रप्रेष्यत्व अन्तहीनसख्यसुतत्यागदारभिक्रजमातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषण क्षेत्रहरणादि आदतायित्वलोपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परधारापहरण मांसादि निषिद्धभक्षणनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहुविधानां सर्वेषां पापानाम् अपरोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशतफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मंत्रतंत्रौषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनित तापत्रय निवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत्समृद्ध्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत्समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री बसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसारसिद्ध्यर्थं संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री परमेश्वर प्रीत्यर्थं बसवेश्वर सन्निधौ अतिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनं च अक्षरकोटि जपयज्ञानाधनं कर्म करिष्ये निर्विघ्नेन परिसमाप्त्यर्थं गणपति प्रार्थनं करिष्ये ओम भद्रं कर्णे विष्णुजामदेवाः भद्रं पश्येमाक्षभिर्जरत्राः स्त्रीरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्तिः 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 प्रार्थनां समर्पयामि ओम नमो षड्बाहवे सेतान्येतिशान्तवरदे नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनामृते नमो नमः स्वस्तिन्द्राजपृषीपदे पृथीनामृते नमो नमः नभ्योषाय विद्याधिरेन्द्रामृते नमो नमः हरिकेशायोपवीतरे पुष्टान् अमृते नमो नमो भवस्य हेत्ये जगतामृते नमो नमो रुद्राजात्राविने क्षेत्रान् पतये नमो नमः सूतायाहं जातमनान् अमृते नमो नमो रोहिताय स्तभवे वृक्षाणामृते नमो नमो मन्त्रिणेवादिदारक्षान् अमृते नमो नमो भवन्तते वारिवस्कृतायुषरीन् अमृते नमो नमः क्षीर्गोजातामृतेर्तीनामृते नमो नमः स्मीताजिधावते सत्त्वनां पतये नमः नमस्सहमानायुर्व्याधिनाव्याधिनीन् अमृते नमो नमः कुभाय निषङ्गिणे अस्तेनान् अमृते नमो नमः निषङ्गिण ईशुधिपते दुष्करान् अमृते नमो नमो विंशते प्रतिविंशते स्तादूनां नमो नमः निचेरवे परिचरायान्यान् अमृते नमो नमः सकाविभ्यो जिघागुं सद्भ्यो नमस्कृतामृते नमो नमः सिमद्भ्यो नक्कन्दरद्रप्रगन्तान् अमृते नमो नमः उष्णीर्णे गिरिचलालकुलुन्तान् अमृते नमो नमः सुमद्भ्यो गन्धाविभ्यश्च ओ नमो नमः आनेभ्यः प्रतिदधानेभ्यस्तमो नमो नमः
आयच्छद्भ्यो विषयभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः समाभ्यः समापतिभ्यश्च वो नमो अश्वेभ्योऽष्टपदिभ्यश्च वो नमः आभ्याधनेभ्यो विन्देभ्यश्च वो नमो नमः उगणाभ्यस्तमतेभ्यश्च वो नमो गच्छेभ्यो गृत्सपतिभ्यश्च वो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो ऋतुभ्योऽर्थेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो तथाकारेभ्यश्च वो नमो नमः पुरारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निशानेभ्यश्च वो नमो नमः ईशोकृभ्यो तन्मगृभ्यश्च वो नमो मृगजभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः आज्ञाधनेभ्यो विविध्यन्तेभ्यश्च वो नमो गुणाभ्यस्तमतेभ्यश्च वो नमो गच्छेभ्यो गच्छपतिभ्यश्च वो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यश्च वो नमो क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः पुराणेभ्यः कुमारेभ्यश्च वो नमो नमः संयुक्तेभ्यो विषादेभ्यश्च वो नमो नमः ईशोकृभ्यो तन्मगृभ्यश्च वो नमो मृगजभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलदेवाय च सिद्धिकण्ठाय च नमः प्रवर्तिने च व्युत्पगैराय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च हृदयविष्टाय च नमो वीरत्राय च नमो अक्षस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो प्रियाय च प्रथमाय च नमः आशवेदाजिराय च नमः शीघ्रियाय च शीध्याय च नमः ऊर्जाय च नमः शून्याय च नमः सोमस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्व्याय च प्रदाय च नमो मध्यमाय च वदुद्धाय च नमो दशन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो यान्याय दक्षेण्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च साम्याय च नमो विद्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्वेनाय च चतुर्थाय च नमः शूराय च भिन्नते च नमो वर्मिणे च मरूथिने च नमो बिम्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रमर्षाय च नमो दूताय च प्रहिताय च नमो निशङ्कने च श्रुते च नमस्तेक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः पूत्याय च च नमो वृषाय च नमो मेघ्याय च विद्युत्याय च नमः एष्ठियाय च नमो वाच्याय च वेष्टियाय च नमो वास्तव्याय च वास्तुवाय च नमस्तोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च शशुभतये च नमो उग्राय च भीमाय च नमो अग्रेवधाय च सूरेवधाय च नमो हन्त्रे च हन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च भजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शीर्षाय च पूल्याय च नमः पार्याय च पार्याय च नमः पुत्रनाय च गोत्रनाय च नमः आधार्याय च राज्याय च नमः श्रुत्याय च भेन्याय च नमः सिकत्याय च प्रमाह्याय च नमः इरण्याय च प्रपथ्याय च नमः सिंहराय दक्षिणाय च नमः प्रवर्तने च पुरस्ते च नमो गोष्ठ्याय च गह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो माह्वरय्याय च हिरेष्ठ्याय च नमः प्रागम्भ्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊर्जाय च शूर्याय च नमः स्पन्द्याय च वह्नहृद्याय च नमो गुणमानाय च विघ्नते च नमः आखिलते च प्रखिलते च नमो श्रीकेभ्यो देवागुंभ्युतेभ्यो नमो क्षीणकेभ्यो नमो जिन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीष्टेभ्यः ॐ शान्ति शान्ति शान्तिः ॐ सहस्राणि सहस्राबाहुवोऽस्तु हेतजः तासामीशारो भगवः प्राचीना मुखाकृतिः सहस्राणि सहस्रशो ये रुद्राणि भूम्यां तेषां सहस्रजोतनेव सन्वारिर्मसि ॐ भूर्भुवस्वरों साम्बसदाशिवमूर्तरेण भूर्भुवस्वरों आवाहयामि आवाहित साम्बसदाशिवमूर्तरेर्मः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादार्घ्योः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नानं करिष्ये
अनङ्करिष्ये ओं नमो भगवते रुद्राय हरे ओं नमस्ते रुद्रमन्यभवतो दशमे नमः नमस्ते स्थिरन्वने बाहुभ्यामृतेर्वः यात इषु शिवतमाशिवं बभूवतेरोः शिवाशरव्याजातवदजानो रुद्रवजा याते रुद्रशिवातोरघोरापापकाशने गजानस्त्रवाचन्द्रवजागिरिहन्ताभिषाकषीः यामिषं गिरिहन्तस्ते शिवाङ्गिरित्रिदाङ्गुरुमाहिकं वेप्रसञ्जगत शिवेरसदात्मागिरिषाच्छावधामति यथा नस्त्रवमित्यगतविष्णुकं सुमनासद अध्यबोधभक्ता प्रथमो दैव्योऽभिषेक अहेयस्तर्वान् भयं सर्वा अष्टदाधान्यः असौयस्ताम्रो अरुणवदभद्रसुमङ्गलः एते भागं रुद्राभितो दिक्षुष्टदा सहस्रो वेदागं हेणयमः असौयोगसत्पतिनीलग्रीवो विलोहितः उतैनं गोपादचन्द्रहार्यः उतैनं विश्वाभूताभिदृष्टोदयात्रः नमोऽस्तु नीलग्रीवारिः साक्षात् विडुरे अथोजे अस्तिरस्वारोहन्देभ्यो नमः प्रमुञ्च धन्वनस्त्वभुजोरार्जोद्याम् शास्त्रयः तैरपराताभगवोप अवदत्यदनुस्तकं सहस्राक्षरदैर्वधे मुखादिमोर्सुप्राभव विद्यन्धरस्कपर्तिरोधोबाणवागुमुत अनेशन्मुक्तेषव आभुरस्तेषङ्गतिः यातेः धर्मेस्तमहस्ते भूदेद्रोः यास्मान् विश्वतस्तमलक्ष्मणापरिभुजा नमस्ते स्वाधाजातामुताय विष्णवे शुभाभ्यामृतैर्वो बाहुभ्यान्तवदन्वरे परिदेशन्तरो हेतरस्मान् मरणक्तो विश्वतः अथोज इषुधिस्तवार्यस्मन्निदेशितम् शम्भवेर्महानमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय कंठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हृदयमाहवेशे नाम्ये दिशान्तर्वैर्वोर्व वृक्षेभ्यो हरिकेशेभ्यो प्रचोदामृतैर्वोर्व सुप्तिञ्जराय त्रिदीपदैवधीदामृतैर्वोर्व सभ्रजाधिरेन्नादामृतैर्वोर्व हरिकेशाजोपविदने पुष्टादामृतैर्वोर्व भवत्हेत्तेजगतामृतैर्वोर्व रुद्राजातुदाविने क्षेत्रादामृतैर्वोर्व सूतायाहुजाजवरादां ततैर्वोर्व रोहिताजस्तमृतैर्ख्यादामृतैर्वोर्व मन्त्रिणे वारिदाख्यादामृतैर्वोर्व वन्दते वारिवस्त्राजौषधेदामृतैर्वोर्व उच्चैर्घोषाय क्रमजतैर्वेदामृतैर्वोर्व सवितायुधामृते सत्तराम्पतैर्मः नमः सहमानाय व्याधनेदामृतैर्वोर्व सुकुभाय निषङ्गिणे स्वेदादामृतैर्वोर्व निषङ्गिण ईशु धीमते तुष्कनादामृतैर्वोर्व देवलिन्दनेस्तादुरामृतैर्वोर्व परिचरायान्यादामृतैर्वोर्व सगादिभ्यो दिघाकुन्दुभ्यो वृष्टामृतैर्वोर्व शिवभ्यो रक्तञ्जलभ्युपगृन्तादामृतैर्वोर्व उष्णीष्णे गिरिचराजकुलिञ्चादामृतैर्वोर्व ईशवद्भ्यो दन्वादिभ्यश्च घोरवोर्म आतन्वानेभ्यः प्रतिदधानेभ्यश्च घोरवोर्म आजच्छद्भ्यो विसृजद्भ्यश्च घोरवोर्वोऽस्यद्भ्यो विद्युद्भ्यश्च घोरवोर्व आसीनेभ्यश्चानेभ्यश्च घोरवोर्म सुमद्भ्यो जाग्रद्भ्यश्च घोरवोर्मस्तिष्ठद्भ्यो धावद्भ्यश्च घोरवोर्म सभाभ्यस्तमादिभ्यश्च घोरवोर्व अश्वेभ्योऽश्वपदिभ्यश्च भो नमः नम आव्याधिनेभ्यो विद्धिन्देभ्यश्च भोरवोर्व उगनाभ्यश्च मरेभ्यश्च भोरवोर्व वृक्षेभ्यो वृक्षपदिभ्यश्च भोरवोर्व प्रातेभ्यो प्रातपदिभ्यश्च भोरवोर्व गणेभ्यो गणपतिभ्यश्च भोरवोर्व विरूपेभ्यो विरूपेभ्यश्च भोरवोर्व महद्भ्याक्षुल्लकेभ्यश्च भोरवोर्वोर्थिभ्यो रथेभ्यश्च भोरवोर्वोर्थेभ्यो रथपतिभ्यश्च भोरवोर्वस्तेनाभ्यस्तेनादिभ्यश्च भोरवोर्वः क्षत्रभ्यः सङ्ग्रहेभ्यश्च भोरवोर्वस्तक्षभ्यो रथकारेभ्यश्च भोरवोर्वः कुलालेभ्यः कर्मारेभ्यश्च भोरवोर्वः पुञ्जिष्टेभ्यो निषादेभ्यश्च घोरवोर्व ईशकृभ्यो दण्डकृभ्यश्च घोरवोर्व मृगदुभ्यश्च निभ्यश्च घोरवोर्वश्वभ्यश्च भो नमः नमो भवाय रुद्राय नमः सर्वाय पशुपतये नमो नीलग्रीवाय श्रीकण्ठाय नमः कवर्धिने तब्जत्तकेदाय नमः सहस्राक्षाय ततसन्तने नमो गिरिजाय विष्णाय नमो वीरस्तवाय नमो अकृष्णाय वामनाय नमो हरेर्वर्षीयसे नमो वृद्धाय संवर्धने नमो प्रियाय प्रथमाय नमः आचमेतादिनाय नमः शीघ्रियाय दशीभ्याय नमः ओर्याय पुण्याय नमः षोडश्याय दीत्याय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय नमो मध्यमाय नमः नमो यज्ञाय बुद्धिजाय नमः सोभ्याय प्रचर्याय नमो याम्याय क्षेम्याय नमः ओवर्याय कल्याण नमः श्लोक्याय नामधान्याय नमो ज्ञाय कक्ष्याय नमः श्रवाय प्रतिश्रवाय नमः आशुषेदाय चातुर्थाय नमः शूराय दावभन्ते नमो ब्रह्मणे नमः रोहिणे नमो बिल्मिने कवचने नमः श्रुताय श्रुतसेनाय नमो दुन्दुभ्याय नमो धृष्टवेद प्रभृषाय नमो धूताय प्रहिताय नमो निगणे
नमस्ते कृष्णेश वेदाग्ने नमस्वायुधाय सतंदने नमस्त्यार्धवत्याय नमस्त्याचार्य दीप्याय नमस्तूत्याय सरस्याय नमो आद्याय तवीषुताय नमस्कूप्याय रावत्याय नमो वृषाय रावृषाय नमो मेघ्याय विद्युत्याय नमः एभ्युजाय रावत्याय नमो वात्याय धरेस्याय नमो वात्याय वास्तुवाय नमस्तोमाय रुद्राय नमस्ताम्राय नमः नमः शंगाय नमः शुभदये नमो भीमाय नमो ग्रेवधाय दूरेवधाय नमो हनीसे नमो मुख्येभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमः जोभवे नमः शंकराय मयस्कराय नमः शिवाय शिवतराय नमस्तीर्थाय भूल्याय नमः पार्याय आर्याय नमः प्रधरणाय प्रोत्रणाय नमः आचार्याय आद्याय नमः शुक्राय भेन्याय नमः सिगत्याय प्रवाक्याय नम इरिल्याय प्रवख्याय नमः किंशिलाय दक्षिणाय नमः कवर्तने पुरस्पदे नमो गोष्ठ्याय गृह्याय नमः सत्याय गेष्ठ्याय नमः सात्याय प्रक्वरेष्ठ्याय नमो प्रदक्षिणयाय गेष्ठ्याय नमः पाकं सत्याय रजस्याय नमः शुष्याय हृत्याय नमो लोक्याय लोलप्याय नमः ऊर्जाय ऊर्जाय नमः प्रज्ञाय ब्रह्मसत्याय नमो ब्रह्माणाय भिक्षते नमः आक्षिरते प्रक्षिरते नमो क्रीकेभ्यो देवानागमृतेभ्यो नमो क्षीणकेभ्यो नमो जन्मकेभ्यो नमः आनिर्हतेभ्यो नमः आनियुक्तेभ्यः द्रापे अन्धरप्रेतनीललोहिता येषां पुरुषाणाम् येषां पशूनां लाभेर्म्बारोमो येषां किञ्चनामृते याते रुद्रशिवातनो शिवा विश्वाहवेषति शिवा रुद्रप्रभेदीतजामृतदीर्घे इमागुं रुद्राय तपसे रुद्रे क्षेत्रीराज प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विष्णुं पुष्टङ्ग्रामे अस्मिन्नातुरं मृणानो रुद्रोदरोपयस्कस्य क्षेत्रीराज नमसा विधेयपते यच्छन्दयोष्टपदायित्रान्तश्यामलवद्रपणितौ मानो महान्तपदमानोद्धकं मानोक्षन्दपदमानोक्षितं मानोभे ब्रह्मोद मातरं प्रजामान् सर्वोर्तरीरः मानस्तोकेन्द्रदेवान् आयुषिमा रोगोर्वानश्वेद्वैतः वीरान्मानोर्त्रमाणोधेरस्कन्दोर्वसाविधेवते आरात्ते गोघ्नवदमूर्हग्ने क्षरद्वीराज संवस्ते अस्तु रक्षा च नो अधिजले प्रोक्ष्यधाचरश्रमच्छत्वरः आह सुहिष्ठुतङ्गत्वञ्जमानं मृगन्न भीमवहत्वग्रं मृडाचरित्रेर्दस्तमानोन्यन्ते सेनाः परिणो रुद्रस्य हेदर्मणक्वरित्रेगत्रमद्रघाजोः अवस्थिरामगमद्वस्तनश्रुवेत्तश्लोकाय धनजाय मृडय नीजुष्टमशिवतमशिवो स्वराभव परमे पुष्ट आदिसंविधारकृत्सम्मतार आदर्शराजभ्रदागहि विकिरीटविरोहितनमस्ते स्तुभगवः यास्ते सहस्रगं हेतुजोन्यमस्मन्दिववन्ददाः सहस्राणि सहस्रनावाकुभोस्तमहेतुजः तासामीचारोधरोपराजीरामघागरी सहस्राणि सहस्रकोजे रुद्रारिभूम्यामि तेषागं सहस्रयोजने वसन्वाग्मसि अस्मिन् महत्तरणवे अन्तरिक्षे भवामि नीलग्रीवाश्रिगन्धा सर्वाधः क्षमात्राः नीलग्रीवाश्रिगन्धादिवं रुद्रा उपस्थिताः ये वृक्षे नीलग्रीवाविलोहिताः ये भूतानामधिपदयोभिषेकासः कपत्नः ये अन्येषु युध्यन्ति पात्रैर्विरोधनान् ये पथाम्बतिरक्षैलव्रताजितः ये तीर्थानि प्रदमन्दरकां तोषगिणः एतां दृष्टपूजाकं सत्सदिशो रुद्राविदस्करे तेषाकं सहस्रजोतनेन संस्मारिपसि नमोर्त्रेभ्यो जय प्रसज्ञाङ्गे अन्तरिक्षे जय विजय सम्मातो वर्षविनमस्तेभ्यो दशप्राचेर्दशदक्षिणा दशप्रदेशेर्दशोदीचेर्दशोर्द्वास्तेभ्यो नमस्तेनो वटयन्दुतेजं विष्णो यश्च नोद्वेष्टितं भोजम्भेर्भामि हर नमः पार्वतीपदये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिबन्धान् मृत्योर्मुक्षीभावृतात् एते सहस्रमयिधम्बाषामृत्योवर्त्याहन्तवे तान् यज्ञस्य वानिदा सर्वानवैरामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राजष्टमे मृत्युर्मे पाहि सदाशिवोम् महाभिषेकस्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धान् समर्पयामि अक्षतान् समर्पयामि पुष्पाणि च समर्पयामि नामपूजां करिष्ये ओम बाबा जीर्मा ज्येष्ठा जीर्मा रौद्र निर्मा काल निर्मा कदवेगल निर्मा बलवेगल निर्मा बल प्रमथिन इवनोन्मन निर्मा नमस्ते पूजां समर्पयामि ओम नमो भगवते सर्वभूतात्मने सकल गुणशक्ति युक्ताय योगाय योगवत्पीठात्मने नमः सुवर्णपीठं समर्पयामि स्वात्म समस्तवजं शुद्धं तामद्य परमेश्वर अरण्यामि भव्यां मूर्त्याम् आवाह्याम्यहम् ओम भूर्भुवस्वरों सशक्ति सांगसायुधवाहन सपरिवार सर्वालंकार श्री धाम सदाशिवोत्तरैरों भूर्भुवस्वरों आवाह्यामि आवाहितो भव समस्ताविदो भव सन्निहितो भव सन्निरुद्धो भव अवगन्धितो भव प्रतीक्रो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्व सान्निध्यं गुरु
ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामरे ऋषिः पङ्क्तिश्चिन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्व्यकुठारं मृगबहुजवरोस्प्रसन्नो महेशः नानालङ्कारदीप्तं सरसिजनिरयो व्याघ्रधर्मात्मवासः ध्येयो मुक्तापरागामृतरसकलिता द्विप्रभः पञ्चवक्त्रः यक्षः कोटीरकोटी घटितहुत्विनरोच्चष्करोत्तुङ्गमौलिः लं पृथिव्यात्मनेव गन्धमुप्यामि आकाशात्मने भावस्तमुप्यामि वायुवात्मने महाधूममुप्यामि क्षमवृदात्मने मा नैवेद्यमुप्यामि संसोमात्मने मातामूर्मसमुप्यामि गन्धादि पञ्चोपचारिं पूज्यकलाराधन ईश्वर्तनमस्तु द्वादशनामूढाङ्गरिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीविरजे नमः रुद्राय नमः शिवाय नमः द्वादशनामूढां समर्पयामि महागणाधीश्वरानु श्री सामनाशूत्राध्यानम् आवाहनं पाद्यं वर्गमादरस्नामस्नोदूपमाग्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्माग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि साज्यं परिवर्तनयुक्तमन्दिरः जोषितं मया इदं ग्रहाणदेवेशात् हिरोक्तिविरापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं मृगो देवश्रीमिः निजो यो न प्रचोदयात् धम्ममृती भव सत्यं त्वत्तेन परिषिञ्चामि महागणाधीश्वराय नमः साम्बसदाशिवमूर्तये महानैवेद्यार्थैनं नालिकेरखण्डं च कदलीफलं महानैवेद्यं निवेदयामि तत्सर्वतमस्तु अमृतोपश्नोति स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षिता मध्ये मध्ये अमृतपानीयं समर्पयामि साम्बसदाशिवमूर्तये महागणाधीश्वराय नमः समर्पितनालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु मङ्गलनीराजने वियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्ववां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो परविघ्नाय नमो उत्तरान्देवर्ज्यामाशास्ते वेदोक्तकर्पूरमङ्गलनीराजदीपं दर्शयामि रक्षान्धारयामि ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठनाथं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतले तस्याजः परः स महेश्वरः साम्बसदाशिवमूर्तये नमः महागणाधीश्वरान् महावीरोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि सर्वान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापुर्मात्मं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सला प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः
वृषभध्वजाय नमः कृत्तिवासनाय नमः कामाङ्गनाशनाय नमः देवदेवेशां श्रीकण्ठाय नमः हराय नमः पार्वती पतये नमः रुद्राय नमः शिवाय नमः प्रसन्नभूलावृन्दार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्ननाशाय नमः गणाधिपाय नमः धूम्रकेतुर्गणाध्यक्षाय नमः महागणपतये नमः प्रसन्नभूलावृन्दार्घ्यं समर्पयामि यस्य स्तनत्याजनामुक्त्या पूजादिक्रियादिषु जीवनं सम्पूर्णदान्याधित्यों नेतवच्युतम् इतः पूर्वं प्राणबुद्धिदेह धर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण हृष्णाय स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा रसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रियतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञा विद्यां बुद्धिं श्रियं बलम् आयुष्यं देर्वारोग्यं देहि मे परमेश्वर ॐ इडा देवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिषगं सषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिकं सैर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचपुत्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोनुपदन्तु ॐ शान्तिः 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 हरिः ॐ